देवराजन्निवासे नमः ओम गणस्थानसमोदाये नमः ओम गजनाथे नमः ओम धारात्मकाये नमः ओम अंबिकाये नमः ओम जगत्कारिण्ये नमः ओम भक्तोद्रवनाशिन्ये नमः ओम सुगुणाये नमः ओम पुष्कराये नमः ओम विद्याये नमः ओम नित्याये नमः ओम विश्वावशंकर्ये नमः ओम महारूपाये नमः ओम महेश्वर्ये नमः ओम माहेन्द्रियाये नमः ओम देव्ये नमः ओम पशुनामप्रदाये नमः ओम कालिकाये नमः ओम देवात्माये नमः ओम बलवामप्रियाये नमः ओम भैरवामभयभैरभ्ये नमः ओम कृष्णाङ्काये नमः ओम परमेन्द्रवल्लभाये नमः ओम सुधाये नमः ओम सत्ये नमः ओम सुरेशिन्ये नमः ओम ब्रह्माजलदायिन्ये नमः ओम स्वरूपिन्ये नमः ओम सुरानामप्रदाये नमः ओम बलाहदेवसम्भूताये नमः ओम श्रोणीवरासे नमः ओम क्रोधिन्ये नमः ओम वीरास्याये नमः ओम शुभदाये नमः ओम अशुभवारिण्ये नमः ओम शत्रूणां वाक्स्तम्भरकारिण्ये नमः ओम शत्रूणां गतिसम्भरकारिण्ये नमः ओम शत्रूणां गतिसम्भरकारिण्ये नमः ओम शत्रूणां आक्षितसम्भरकारिण्ये नमः ओम शत्रूणां अगसम्भिने नमः ओम शत्रूणां जपसम्भिन्ये नमः ओम शत्रूणां विग्रहकारिण्ये नमः ओम इष्टानुग्रहकारिण्ये नमः ओम सर्वाशत्रुषयाकर्ये नमः ओम भैरवत्याये नमः ओम सर्वास्त्रविद्वेषणकारिण्ये नमः ओम इंद्रात्मकाये नमः ओम इंद्ररोपिण्ये नमः ओम तंत्ररोपिण्ये नमः ओम वीणात्मकाये नमः ओम देवदेव्ये नमः ओम श्रेयस्कर्ये नमः ओम सिद्धिदात्मप्रदायिन्ये नमः ओम अष्टालक्ष्मीराजिन्ये नमः ओम संप्रदायिन्ये नमः ओम सौख्याकारिण्ये नमः ओम भवाराये नमः ओम सप्तवाराये नमः ओम भगवत्ये नमः ओम ईश्वर्ये नमः ओम सर्वाराध्याये नमः ओम सर्वमयाये नमः ओम सर्वालोकात्मकाये नमः ओम ईशानाये नमः ओम बृहत्पालाये नमः श्रीमन्महादेवताभ्यो नमः श्रीपाराही देवता अष्टोत्तरनामपुरुषाञ्चां विश्वे तदा श्रीपाराही देवता पादजनामस्तोत्रम् ओम ऐग्रीवमुवाच शृणोद्वादजनामाने तस्य देव्य गुणोद्भवः यदा कर्णानमन्त्रेण विदन्ना सभविष्यते पंचमे दण्डनादाञ्च साङ्केता समयेश्वरे तदा समाय सङ्केता वाराये प्रोत्रिणी शिव वार्ताले महातेना विघ्नाचक्रेश्वरी तदा अरिज्ञाचेति सम्प्रोक्ता नामा द्वादशकं मुने नामद्वादशकाभिज्ञा वृक्षा पञ्चरमध्यगाः सङ्गामे दुःखमाप्नोति न कदाचन मानव एतार्नामाभिरापस्या सङ्केतं बहुदष्टो तेजामानुग्रहर्ताम प्रजाशाला पुनः यदि श्रीब्रह्माण्डपुराणे ललिताभ्याक्षेर सप्तादशोऽध्याय श्रीवाराही पादनामस्तोत्रो श्रीब्रह्मदेवताभ्यो नमः दुर्गाभूतबालानञ्च पठित्वा ॐ आदवेदजेन नमाम सोममरादे यदो निदादिवेदः सरः परजदति दुर्गाणि विश्वानावे वसन्तं दरितादग्निः तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं करमवलेतु जिष्णाः दुर्गां देवेगं शरणमहं प्रपद्ये सुदरतिदरते नमः अग्ने त्वं बालयानं यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओषप्रदवे बहुलानभोरवे भवातोकायतनयायुयो विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननामादरिदादिवरजे अग्नेहद्रवन्मनसा गृहाणोऽस्माकं भूतविदातमोनाः प्रदराजितपुंसहमानमग्रमग्निकुम्मभेमापरमादस्नाः सरप्सरजदति दुर्गानि विश्वाचामदेवो हदिविरिनादग्निः प्रत्नोषकमेभ्यो हत्वरे चोदनाथबोधानं याचत्सि स्वां चाः गणेतरवां विप्रयस्पालभ्यन्ततो भगवाजिस्वा स्वविरदिष्टमयितो निषिक्तं तवेन्द्र विष्णोरमसन्तरेम नागस्तविष्टमृगसम्पदा नो वैष्णवे लोकयमादयन्ताः श्रीमन्महादेवताभ्यो दुर्गादेवताभ्यो नमः दुर्गासूतप्रदानेन दुर्गासूतपारानञ्च पठित्वा हां सुगन्धविलेपं
అగ్గిపెట్టి అటు కొబ్బరికాయ కొట్టి తీసుకొచ్చేయడం ఎవరిది కొట్టి ఎవరు కొట్టి తీసుకొచ్చు ఎవరో ఒకరు కొట్టి తీసుకొచ్చు నైవేద్యం తీసుకెళ్ళి ఇప్పుడు వండింది కదా మళ్ళీ తీసుకెళ్ళి తెచ్చానా ओम हावनस्तरसोवेदगन्धाढ्यो धूपोत्तमामहाग्रे सर्वदेवानां धूपोऽयं प्रतिगृहीतां दूरसे दूरतं योः दूरतितं सूरवयं सुगन्धधूपमाग्रपूषान् करिष्ये धूपं दर्शयामि साक्षात् प्रत्यक्षदेवं दर्शयामि ओम भूर्भुवस्वः तस्य पितृव्रेण्यं भृगो देवस्त्रीमहि यायोनं प्रचोदयात् सत्यं त्वरेण मनोदोषस्थानसम्भो प्रेणा सभाना स्वायाना स्वावधाना स्वासभाना स्वा ब्रह्मणे स्वाहा मध्ये मध्ये वाणि स्वोपचार्यां वादोपचार्यां सुधमकाचमनिहां सुदुर्भयां नमस्कारान् च गृहातोः भोगे वृत्तकरभूरे नागवल्लुक्ता चूर्णसमायुक्ता ताम्बूलां प्रतिगृहीयतां दध्यात् शृणोदकेन ताम्बूलान् निवेदयामि श्रीमन्महादेवतां योमहाकथां एकाय नमो नमः आरति మంగళ పాట పాడుతున్న వార్తల జ్ఞానశాంకులు ఆర్పడ వార్త ఏదో మంగళం పాట అన్నది आगमनीहासर्पयामि नमस्कारान् च कुर्यात्
बोल वाराही माता की जय। जगदम्बे विश्ववारिणी माता की जय। बोल श्री नल्लकोजम्मा तल्ली की जय। कामराजाय वृंदावने नमो यम्बे स्वाहाय गुरवे समय कामान् कामाक्षवे भो कामेश्वरो मे शवनो ददात कुबेराय मे शवनाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायु ओम तदात्मा ओम तत्सत्यो ओम तत्सर्वो अन्तश्चर्गो देहावाया विश्वमूर्तसो वामघ्नश्चं विष्कारस्तं रुद्रस्तं विष्णुस्तं ब्रह्मात्मं प्रजापते मा भोजोदसं तं ब्रह्मभोर्भुवस्वरं ईजानस्सर्वविद्यानां हीश्वरः सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे सदा शिवोऽम् कात्यायनाय विद्महे कन्याकुमारधीमहे तन्नो दुर्गप्रचोदयात् महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मीप्रचोदयात् ॐ तत्पुरुषा विद्महे भीनावाणी च धीमहि तन्नो वाणिप्रचोदयात् मूलप्रदक्षिणं చేసుకుని అందరూ కూడా ఓం యాని కాని పాపాని మహాన్ దౌడాని తాని తాని ప్రదక్షిణంతే ప్రదక్షిణం పదే పదే పాపోహం పాపకర్మాణం పాపాత్మ పాపసంభవాన్ రాయవాన్ కృపయా దేవాశరణాగతవత్సల अन्नदाचरणं नास्ति त्वमेव जन्मः तस्मात् कारुण्यभावेन रक्ष रक्षों श्री वाराही देवता जन्मत्वं रक्ष रक्षो श्री वाराही देव्ये नमः रक्ष रक्षो श्री वाराही देव्ये नमः रक्ष रक्षो श्री वाराही देव्ये नमः वाराही माता की जय। जगदम्बे विश्ववारिणी माता की जय। अक्षंतले नमस्कार बोलो बोल बेस नमस्कार गोत्रोत्पत्स्य गोत्रोत्पत्स्य दासनवदेस्य नरसिंहनवदेस्य रामकृष्णानवदेस्य ललितानवदेस्य गोपालकृष्णानवदेस्य साधनानवदेस्य कण्ठेनवदेस्य सान्ध्यनवदेस्य शिवधोनवदेस्य श्रीहान्नवदेस्य षण्मुखनवदेस्य सहा ममाक्षेमस्ते तदेरवीरजा शिवे शतभान्तदादके शृण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते
ఎదురుగా పోసి.